मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। अस्त्रयाचम्याः। ॐ केशवाय नमः। ॐ माधवाय नमः। ॐ नारायणाय नमः। ऋषिकेशाय नमः। हस्तौ प्रक्षाल्य अपरशुद्धिः। ॐ अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सवायभ्यन्तरा शुचिः। आसनशुद्धिः स्योना पृथिविनो भवान् क्षरा निवेशने यच्छानः श्रमासप्रथा। हस्ते गन्धाक्षतमादाय मङ्गलमन्त्रान् पठेयुः। हरिः ॐ माध्यौ शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वेदेवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीयसे ततो नो अभयम्। कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु सर्वारिष्टस्वान्तिर्भवतु सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं मानं ब्रह्मा विष्णु महेश्वरान् सरस्वती प्रणम्यादौ धर्मकार्यार्थसिद्धये। अथ संकल्पः। पुष्पटोकरी दान संकल्पम्। ॐ विष्णु विष्णु विष्णोः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञा प्रवर्तमानस्यातिब्रह्मणोनि द्वितीये प्रार्थे श्रीसुवेदबाराकल्पे वैवस्वतमन्मन्त्रे अष्टाविंशतितमे युगे कलियुगे कलिप्रथम चरणे बौद्धावतारे भूर्लोके जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्तान्तर्गत ब्रह्मावर्तैकदेशे मध्यप्रदेशे ग्वालियर संभागान्तर्गत जिलामण्डलान्तर्गते मातुश्री पीताम्बरादेव्याः सन्निधौ श्री आश्रमेः श्री आश्रमे हेतुयासीतिसचकं श्री सिद्धार्थीनां के संवत्सरे रवि दक्षिणायने महामङ्गलप्रथमासानां मासोत्तमे मासे शुभपुण्यतिथौ बृहस्पतिवासरतायां मोचित्रा नक्षत्रे शुभयोगे करणे तुलाराशिस्थे श्रीचन्द्रे मिथुन राशिस्थे श्री सूर्ये कर्क राशिस्थे श्री सूर्य मिथुन राशिस्थे देवराजगुरु बृहस्पति यथा यथानां राशिस्थान स्थे सुसत्सु शुभे योगे एवं ग्रहगुणगण विशेषण विशिष्टायां स्वमहापुण्यतिथौ अमुक गोत्रोत्पन्नोऽहं नाम्नोऽहं यजमानस्य प्रतिनिधिभूतोऽहं। गोत्र नाम ले लीजिए। कश्यप गोत्रोत्पन्नस्य मधुकर वैभव मधुकर भामरे फूल टोकरी अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य आशीष राय फूल टोकरी अर्पणमस्तु। सांडिल्य गोत्रोत्पन्नस्य अरुणब बनर्जी नामधेयस्य फूल टोकरी अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य दीपक कुंदर फूल टोकरी अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अभिषेक तिवारी फूल टोकरी अर्पणमस्तु। बिंदल गोत्रोत्पन्नस्य प्रतीक सराफ फूल टोकरी अर्पणमस्तु। कौशिक गोत्रोत्पन्नस्य सतीश कुमार सिंह फूल टोकरी अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य अश्विनी नक्षत्र जन्मजा मेष राशि सत्यनारायणा फूल टोकरी अर्पणमस्तु। सत्यासन्तु यजमानस्य कामः जगदम्बा अर्पणमस्तु। नारियल दान संकल्पम। ॐ विष्णु विष्णु विष्णुः पूर्वोच्चारत ग्रह गुणगण विशेषण विशिष्टायां स्वमहापुण्यतिथौ मुग्गोत्रोत्पन्नोऽहं नाम्नोऽहं यजमानस्य प्रतिनिधिस्वरूपेण भारद्वाज गोत्रोत्पन्नस्य पंकज पारीख नारियल अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य वैभव मधुकर भामरे नारियल अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य आशीष राय नारियल अर्पणमस्तु। कश्यांडल्य गोत्रोत्पन्नस्य अरुणव बनर्जी नारियल अर्पणमस्तु। सिंगल गोत्रोत्पन्नस्य चिराग गुप्ता नारियल अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य मनोज रहेजा नारियल अर्पणमस्तु। नागस्य गोत्रोत्पन्नस्य सुबरा अरविंद मोहंती नारियल अर्पणमस्तु। बैंस गोत्रोत्पन्नस्य वीरेन्द्र नारियल अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अभिषेक तिवारी नारियल अर्पणमस्तु। कौशिक गोत्रोत्पन्नस्य सतीश कुमार सिंह नारियल अर्पणमस्तु। कौंडल गोत्रोत्पन्नस्य संदीप कुमार डोगरा नारियल अर्पणमस्तु। कुल्लर गोत्रोत्पन्नस्य कमलदीप सिंह नारियल अर्पणमस्तु। यादव गोत्रोत्पन्नस्य गोकुल कन्नन नारियल अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य शून्य मेष राशि सत्यनारायण नारियल अर्पणमस्तु। सत्या सन्तु यजमानस्य कामः जगदम्बा अर्पणमस्तु। ओम विष्णु विष्णु विष्णु। पूर्वोच्चारित ग्रह गुणगण विशेषण विशिष्टायां शुभ महापुण्यतिथौ अमुक गोत्रोत्पन्नोऽहं नाम्नोऽहं यजमानस्य प्रतिनिधिस्वरूपेण कौशिक गोत्रोत्पन्नस्य सत्यमंगल कमलाकर रेगे पीला धागा अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य वैभव मधुकर भामरे पीला धागा अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य ओरल एंड मैक्सिलोफेशियल सर्जरी फूल टोकर नारियल पीला धागा अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य ध्रुव ज्योति चौधरी पीला धागा अर्पणमस्तु। श्री वत्स गोत्रोत्पन्नस्य कृष्ण अय्यर पीला धागा अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य आशीष राय पीला धागा अर्पणमस्तु। नायट्री अप्पा काशी अप्पा गोत्रोत्पन्नस्य चित्रा पीला धागा अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य मीना टेरोन पीला धागा अर्पणमस्तु। सांडिल्य गोत्रोत्पन्नस्य अरुणव बनर्जी पीला धागा अर्पणमस्तु। सांडिल्य गोत्रोत्पन्नस्य अर्णबी बेज पीला धागा अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य मनोज रहेजा पीला धागा अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य फ्रांसिस विक्टोरिया पीला धागा अर्पणमस्तु। सुखदेव गोत्रोत्पन्नस्य चिरंजीव दास पीला धागा अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य मार्को क्लाउडियो कोराडी पीला धागा अर्पणमस्तु। कौशिका गोत्रोत्पन्नस्य नंदिनी अलगर पीला धागा अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य दीपक कुंदर पीला धागा अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अभिषेक तिवारी पीला धागा अर्पणमस्तु। बिंदल गोत्रोत्पन्नस्य प्रतीक सराफ पीला धागा अर्पणमस्तु। कौशिक गोत्रोत्पन्नस्य सतीश कुमार सिंह पीला धागा अर्पणमस्तु। गर्ग गोत्रोत्पन्नस्य पद्मज पीला धागा अर्पणमस्तु। खुल्लर गोत्रोत्पन्नस्य कमलदीप सिंह पीला धागा अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य सिद्धार्थ मिश्रा पीला धागा अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य अश्विनी नक्षत्र मेष राशिः सत्यनारायण पीला धागा अर्पणमस्तु। शिवा गोत्रोत्पन्नस्य बी सुब्रह्मण्यम पीला धागा अर्पणमस्तु। सत्या सन्तु यजमानस्य कामः जगदम्बा अर्पणमस्तु। श्रृंगार थाली दान संकल्पम। ओम विष्णु विष्णु विष्णु। श्रीमद्भगवतो महापुरुषस्य पूर्वोच्चारित ग्रह गुणगण विशेषण विशिष्टायां सो महापुनस्थौ मुख गोत्रोत्पन्नोऽहं नाम्नोऽहं यजमानस्य प्रतिनिधिस्वरूपेण कश्यप गोत्रोत्पन्नस्य वैभव मधुकर भामरे श्रृंगार थाली अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य आशीष राय श्रृंगार थाली अर्पणमस्तु। सांडिल्य गोत्रोत्पन्नस्य अरुणव बनर्जी श्रृंगार थाली अर्पणमस्तु। सिंगल गोत्रोत्पन्नस्य चिराग गुप्ता श्रृंगार थाली अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अनमोल संजीव श्रृंगार थाली अर्पणमस्तु। सुखदेव गोत्रोत्पन्नस्य चिरंजीव दास श्रृंगार थाली अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अभिषेक तिवारी श्रृंगार थाली अर्पणमस्तु। कौशिक गोत्रोत्पन्नस्य सतीश कुमार सिंह श्रृंगार थाली अर्पणमस्तु। खुल्लर गोत्रोत्पन्नस्य कमलदीप सिंह श्रृंगार थाली अर्पणमस्तु। यादव गोत्रोत्पन्नस्य गोकुल कन्नन श्रृंगार थाली अर्पणमस्तु। श्री वत्सासा गोत्रोत्पन्नस्य गुरु गंथु विनय कुमार रोस श्रृंगार थाली अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य सुनी नक्षत्र मेष राशि सत्यनारायण श्रृंगार थाली अर्पणमस्तु। शिवा गोत्रोत्पन्नस्य बी बाल सुब्रह्मण्यम श्रृंगार थाली अर्पणमस्तु। सत्या सन्तु यजमानस्य कामाः जगदम्बा अर्पणमस्तु। पीतवस्त्रदानसङ्कल्पम्। ॐ विष्णु विष्णु विष्णोः पूर्वोच्चारसङ्कल्पः ग्रहगुणगणविशेषण विशिष्टायां सब महापुण्यतिथौ अमुक गोत्रोत्पन्नोऽहं नाम्नोः यजमानस्य प्रतिनिधिस्वरूपेण कश्यप गोत्रोत्पन्नस्य वैभव मधुकर भामरे पीतवस्त्रार्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य आशीष राय पीतवस्त्रार्पणमस्तु। सांडल्य गोत्रोत्पन्नस्य अरुणव बनर्जी पीतवस्त्रार्पणमस्तु। कश्यप गोत्रोत्पन्नस्य मार्को क्लाउडियो कोराडी पीतवस्त्रार्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अभिषेक तिवारी पीतवस्त्र अर्पणमस्तु। कौशिक गोत्रोत्पन्नस्य सतीश कुमार सिंह पीतवस्त्रार्पणमस्तु। कौंडल गोत्रोत्पन्नस्य संदीप कुमार डोगरा पीतवस्त्रार्पणमस्तु। श्रीवत्स गोत्रोत्पन्नस्य संसृति शर्मा पीतवस्त्रार्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य अश्विनी नक्षत्रमेष राशिः सत्यनारायणा पीतवस्त्रार्पणमस्तु। सत्यासन्तु यजमानस्य कामः जगदम्बा अर्पणमस्तु। चूड़ी ओम विष्णु विष्णु विष्णोः पूर्वोच्चारतग्रहगुणगण विशेषण विशिष्टायां स्व महापन्तौ गोत्रोत्पन्नोऽहं नाम्नोऽहं यजमानस्य प्रतिनिधिभूतोऽहं कश्यप गोत्रोत्पन्नस्य वैभव मधुकर भामरे चूड़ी अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य विवेक राम प्रसाद श्रीवात्सव चूड़ी अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य दीपा बालगोपाल चूड़ी अर्पणमस्तु। मालिक गोत्रोत्पन्नस्य हर्षिता चूड़ी अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य आशीष राय चूड़ी अर्पणमस्तु। सांडल्य गोत्रोत्पन्नस्य अरुणव बनर्जी चूड़ी अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य तारिका निगम चूड़ी अर्पणमस्तु। सांडल्य गोत्रोत्पन्नस्य अर्णवी बेज चूड़ी अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य मनोज रहेजा चूड़ी अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य रचिता विश्वास चूड़ी अर्पणमस्तु। सुखदेव गोत्रोत्पन्नस्य चिरंजीवदास चूड़ी अर्पणमस्तु। गौतम गोत्रोत्पन्नस्य तुहिनांशु मिश्रा चूड़ी अर्पणमस्तु। षड्मर्शनं गोत्रोत्पन्नस्य शंकर वैद्यनाथन चूड़ी अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य सौम्यकांता लेखा चूड़ी अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य स्वास्तिका चूड़ी अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अभिषेक तिवारी चूड़ी अर्पणमस्तु। कंसल गोत्रोत्पन्नस्य शांतनु अग्रवाल चूड़ी अर्पणमस्तु। मेढा राशि सास्मी बाईजूपोल चूड़ी अर्पणमस्तु। अंकराव चूड़ी अर्पणमस्तु। पत्रकार अमरीश ठाकुर चूड़ी अर्पणमस्तु। कौशिक गोत्रोत्पन्नस्य सतीश कुमार सिंह चूड़ी अर्पणमस्तु। संघाई गोत्रोत्पन्नस्य सम्यक जैन चूड़ी अर्पणमस्तु। कौंडल गोत्रोत्पन्नस्य संदीप कुमार डोगरा चूड़ी अर्पणमस्तु। वत्स गोत्रोत्पन्नस्य संस्कृति शर्मा चूड़ी अर्पणमस्तु। बाबा उमाकांत त्रिपाठी बीजेपी चूड़ी अर्पणमस्तु। खुल्लर गोत्रोत्पन्नस्य कमलदीप सिंह चूड़ी अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य सागर पुथरन चूड़ी अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य कुलदीप शर्मा चूड़ी अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य बासु कुमार चूड़ी अर्पणमस्तु। श्रीवत्सासा गोत्रोत्पन्नस्य गोरुगंथु विनय कुमार रोस चूड़ी अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य अश्विनी नक्षत्रमेष राशि सत्यनारायणा चूड़ी अर्पणमस्तु। शिवा गोत्रोत्पन्नस्य बी विष्णु प्रशांत चूड़ी अर्पणमस्तु। गुजनीला गोत्रोत्पन्नस्य राजा वीरेंद्र विजय नगरम चूड़ी अर्पणमस्तु। सत्यासन्तु यजमानस्य कामः जगदम्बा अर्पणमस्तु। ओम विष्णु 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 पूर्वोच्चार संकल्पः ग्रहगुणगण विशेषण विशिष्टायां सोमहापन्तमगोत्रोत्पन्नोऽहं नाम्नोऽहं यजमानस्य प्रतिनिधिस्वरूपेण कश्यप गोत्रोत्पन्नस्य वैभव मधुकर भामरी हल्दी गांठमाला अर्पणमस्तु। सेरेना मेरी मैथ्यू श्रृंगार हल्दी गांठमाला अर्पणमस्तु। मालिक गोत्रोत्पन्नस्य हर्षिता हल्दी गांठमाला अर्पणमस्तु। अंगिरसा महारूसी गोत्रोत्पन्नस्य नमीत कुमार चेट्टी पेल्ली श्रवण नक्षत्र हल्दी गांठमाला अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य पूजन दर्गन हल्दी गांठमाला अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य आशीष राय हल्दी गांठमाला अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य आशीष राय हल्दी गांठमाला अर्पणमस्तु। सांडल्य गोत्रोत्पन्नस्य अरुणभ बनर्जी हल्दी गांठमाला अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य तारिका निगम हल्दी गांठमाला अर्पणमस्तु। सांडिल्य गोत्रोत्पन्नस्य अर्णवी बीज हल्दी गांठमाला अर्पणमस्तु। गार्गी गोत्रोत्पन्नस्य सुदीप्त मजूमदार भट्टाचार्य हल्दी गांठमाला अर्पणमस्तु। संकृत गोत्रोत्पन्नस्य सौरभ शुक्ला हल्दी गांठमाला अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य मनोज रहेजा हल्दी गांठमाला अर्पणमस्तु। नागस्य गोत्रोत्पन्नस्य सुबरा अरविंद मोहंती हल्दी गांठमाला अर्पणमस्तु। बैंस गोत्रोत्पन्नस्य वीरेंद्र हल्दी गांठमाला अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य नताशा हजारिका हल्दी गांठमाला अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य दीपक कुंदर हल्दी गांठमाला अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अभिषेक तिवारी हल्दी गांठमाला अर्पणमस्तु। बिंदल गोत्रोत्पन्नस्य प्रतीक सराफ हल्दी गांठमाला अर्पणमस्तु। वत्स गोत्रोत्पन्नस्य अनीता हल्दी गांठमाला अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य प्रवीण कुमार उपाध्याय हल्दी गांठमाला अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य इंद्रनील चटर्जी हल्दी गांठमाला अर्पणमस्तु। गुरुतम गोत्रोत्पन्नस्य काका प्रफुल्ल कुमार रतिलाल हल्दी गांठमाला अर्पणमस्तु। कौशिक गोत्रोत्पन्नस्य सतीश कुमार सिंह हल्दी गांठमाला अर्पणमस्तु। कौंडल गोत्रोत्पन्नस्य संदीप कुमार डोगरा हल्दी गांठमाला अर्पणमस्तु। वत्स गोत्रोत्पन्नस्य संस्कृति शर्मा हल्दी गांठमाला अर्पणमस्तु। खुल्लर गोत्रोत्पन्नस्य कमलदीप सिंह हल्दी गांठमाला अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अपर्णा सेठे हल्दी गांठमाला अर्पणमस्तु। यादव गोत्रोत्पन्नस्य गोकुल कन्नन हल्दी गांठमाला अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य सिद्धार्थ मिश्रा हल्दी गांठमाला अर्पणमस्तु। गौतम गोत्रोत्पन्नस्य अरुण हल्दी गांठमाला अर्पणमस्तु। शिवासिया गोत्रोत्पन्नस्य राजेश कुमार शिवासिया हल्दी गांठमाला अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य अश्विनी नक्षत्र मेष राशि सत्यनारायण हल्दी गांठमाला अर्पणमस्तु। सत्या सन्तु यजमानस्य कामाः। कन्नी फट गई। ओम विष्णु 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 पूर्वोच्चारत ग्रह गणगुण विशेषण विशिष्टायां शुभ महापन्तौ अमुक गोत्रोत्पन्नोऽहं नाम्नोऽहं यजमानस्य प्रतिनिधिस्वरूपेण कश्यप गोत्रोत्पन्नस्य वैभव मधुकर भामरे पीला चंदन अर्पणमस्तु। सेरेना मेरी मैथ्यूज पीला चंदन अर्पणमस्तु। मालिक गोत्रोत्पन्नस्य हर्षिता पीला चंदन अर्पणमस्तु। कुत्सस गोत्रोत्पन्नस्य प्रणब कुमार सुबोध शुक्ला पीला चंदन अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य आशीष राय पीला चंदन अर्पणमस्तु। नायट्रियप्पा काशीयप्पा गोत्रोत्पन्नस्य चित्रा पीला चंदन अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य ममता जयस्वाल पीला चंदन अर्पणमस्तु। सांडल्य गोत्रोत्पन्नस्य अरुणव बनर्जी पीला चंदन अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य तारिका निगम पीला चंदन अर्पणमस्तु। सांडिल्य गोत्रोत्पन्नस्य अर्णवी बेज पीला चंदन अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य मनोज रहेजा पीला चंदन अर्पणमस्तु। नागस्य गोत्रोत्पन्नस्य सुभरा अरविंद मोहंती पीला चंदन अर्पणमस्तु। सुखदेव गोत्रोत्पन्नस्य चिरंजीवदास पीला चंदन अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य मार्को क्लाउडियो कोराडी पीला चंदन अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य नताशा हजारिका पीला चंदन अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य दीपक कुंदर पीला चंदन अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अभिषेक तिवारी पीला चंदन अर्पणमस्तु। मेडा राशि गोत्रोत्पन्नस्य सास्मी बाईजू पॉल पीला चंदन अर्पणमस्तु। कौशिक गोत्रोत्पन्नस्य सतीश कुमार सिंह पीला चंदन अर्पणमस्तु। कौंडल गोत्रोत्पन्नस्य संदीप कुमार डोगरा पीला चंदन अर्पणमस्तु। वत्स गोत्रोत्पन्नस्य संस्कृति शर्मा पीला चंदन अर्पणमस्तु। खुल्लर गोत्रोत्पन्नस्य कमलदीप सिंह पीला चंदन अर्पणमस्तु। यादवा गोत्रोत्पन्नस्य गोकुल कन्नन पीला चंदन अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य अश्विनी नक्षत्र मेषराशि सत्यनारायण पीला चंदन अर्पणमस्तु। सत्या सन्तु यजमानस्य कामः जगदम्बार्पणमस्तु। कुमकुम दान संकल्पम। ओम विष्णुर्विष्णु विष्णोः पूर्वोच्चार संकल्पः ग्रह गुणगण विशेषण विशिष्टायां शुभ महापुण्यतौ अमुक गोत्रोत्पन्नोऽहं नामनोऽहं यजमानस्य प्रतिनिधिस्वरूपेण नामनोऽहं प्रतिनिधिस्वरूपेण शिवा गोत्रोत्पन्नस्य नटराजन भानुमती हेमलता आतिथ्य ईश कुमकुम अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य पंकज पारीक कुमकुम अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य वैभव मधुकर भामरे कुमकुम अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य धनिष्ठा नक्षत्र श्वेताली उज्ज्वला कुमकुम अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य आशीष राय कुमकुम अर्पणमस्तु। नायट्रियप्पा काशीयप्पा गोत्रोत्पन्नस्य चित्रा कुमकुम अर्पणमस्तु। सांडिल्य गोत्रोत्पन्नस्य अरुणव बनर्जी कुमकुम अर्पणमस्तु। सिंगल गोत्रोत्पन्नस्य चिराग गुप्ता कुमकुम अर्पणमस्तु। गार्ग गोत्रोत्पन्नस्य निखिल उपाध्याय कुमकुम अर्पणमस्तु। सांडिल्य गोत्रोत्पन्नस्य अर्णबी वेज कुमकुम अर्पणमस्तु। गार्ग गोत्रोत्पन्नस्य सुदीप्त मजूमदार भट्टाचार्य कुमकुम अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य मनोज रहेजा कुमकुम अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य रचिता विश्वास कुमकुम अर्पणमस्तु। बैंस गोत्रोत्पन्नस्य वीरेन्द्र कुमकुम अर्पणमस्तु। सुखदेव गोत्रोत्पन्नस्य चिरंजीव दास कुमकुम अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य सौम्यकांता लेखा कुमकुम अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य दीपक कुंदर कुमकुम अर्पणमस्तु। कौंडिन्य गोत्रोत्पन्नस्य लीला बहादुर खत्री कुमकुम अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अभिषेक तिवारी कुमकुम अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अभिषेक तिवारी कुमकुम अर्पणमस्तु। कौशिक गोत्रोत्पन्नस्य सतीश कुमार सिंह कुमकुम अर्पणमस्तु। कौंडल गोत्रोत्पन्नस्य संदीप कुमार डोगरा कुमकुम अर्पणमस्तु। खुल्लर गोत्रोत्पन्नस्य कमलदीप सिंह कुमकुम अर्पणमस्तु। पशुपूनुल्ला गोत्रोत्पन्नस्य कुमार कोनाथम कुमकुम अर्पणमस्तु। यादवा गोत्रोत्पन्नस्य गोकुल कन्नन कुमकुम अर्पणमस्तु। श्रीवत्सासा गोत्रोत्पन्नस्य गोरु गंथु विनय कुमार रोस कुमकुम अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य सिद्धार्थ मिश्रा कुमकुम अर्पणमस्तु। शिवगोत्रोत्पन्नस्य बी मुरलीधरन कुमकुम अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य अश्विनी नक्षत्र मेष राशि सत्यनारायण कुमकुम अर्पणमस्तु। सत्या सन्तु यजमानस्य कामः जगदम्बा अर्पणमस्तु। हरद्रायुक्त दधिदान संकल्पम। अभिषेक करेंगे, अभिषेक। भर के डालना, कंटिन्यू डालते रहना आप। ओम विष्णु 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 पूर्वोच्चार संकल्पः ग्रह गौणगण विशेषण विशिष्टायां सौ महापनतमुख गोत्रोत्पन्नोऽहं यजमानस्य प्रतिनिधिभूतोऽहं नाम्नोऽहं कश्यप गोत्रोत्पन्नस्य वय मधुकर भामरे। हल्द्रायुक्त दही अर्पणमस्तु। कश्यप भरद्वाज गोत्रोत्पन्नस्य आशीष राय हद्रा मिश्र दही अर्पणमस्तु। नायट्री अप्पा काशी अप्पा गोत्रोत्पन्नस्य चित्रा हल्दी मिश्र दही अर्पणमस्तु। सांडल्य गोत्रोत्पन्नस्य अरुणव बनर्जी हद्रा मिश्र दही अर्पणमस्तु। गार्ग गोत्रोत्पन्नस्य निखिलोपाध्याय हल्दी मिश्र दही अर्पणमस्तु। सांडल्य गोत्रोत्पन्नस्य अर्णबी वेज हल्दी मिश्र दही अर्पणमस्तु। सांडल्य गोत्रोत्पन्नस्य अर्णबी वेज हरिद्रायुक्त दही अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य मनोज रहेजा हरिद्रायुक्त दधि अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य मार्को क्लाउडियो कोराडी हरिद्रायुक्त दही अर्पणमस्तु। रोहित कश्यप गोत्रोत्पन्नस्य सुनील विश्वास हरिद्रायुक्त दही अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य अभिषेक तिवारी हरिद्रायुक्त दधि अर्पणमस्तु। कौशिक गोत्रोत्पन्नस्य सतीश कुमार सिंह हरिद्रायुक्त दधि अर्पणमस्तु। कौंडल गोत्रोत्पन्नस्य संदीप कुमार डोगरा हल्दी मिश्रित दधि अर्पणमस्तु। खुल्लर गोत्रोत्पन्नस्य कमलदीप सिंह हल्दी मिश्रित दधि अर्पणमस्तु। पशुनुपूला गोत्रोत्पन्नस्य कुमार कोनाथम हरिद्रायुक्त दधि अर्पणमस्तु। यादवा गोत्रोत्पन्नस्य गोकुलकन्नन हरिद्रायुक्त दधि अर्पणमस्तु। श्रीवत्सासा गोत्रोत्पन्नस्य गौरुगन्धु विनय कुमार रोस हरिद्रायुक्त दधि अर्पणमस्तु। भारद्वाज गोत्रोत्पन्नस्य अश्विनी नक्षत्र मेष राशिः सत्यनारायण हरिद्रायुक्त दधि अर्पणमस्तु। शिवा गोत्रोत्पन्नस्य बी इंदिरानी हरिद्रायुक्त दधि अर्पणमस्तु। कश्यप गोत्रोत्पन्नस्य स्वास्तिका सिंह हरिद्रायुक्त दधि अर्पणमस्तु। सत्या सन्तु यजमानस्य कामः जगदम्बा अर्पणमस्तु। सर्वाबाधा विनिर्मुक्तो धनधान्यस्तान्विता मनुष्यो मत्प्रसादेन भविष्यति न संशयः। जल थोड़ा सा छोड़ेंगे। ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्तयाश्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कृणा जामा अवलिप्ता रौद्रा नभो रूपा पार्जन्याः। शुद्धोदकस्नानं समर्पयामि वस्त्रोपवस्त्रं रखिए वस्त्र। हाँ। ॐ उपैतु मां देवसखा कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे वस्त्रोपवस्त्रं समर्पयामि। कौन सी ध्यान? अच्छा ध्यान बोला। ॐ शक्तिस्वरूपा सुमंगलकारिणी काज सवारती हो सबके माँ, होती कृपा जो तुम्हारी रहे तो बने सब काज न देर लगे माँ। सीता ने पूजा तुम्हारी किया तो प्रसन्न हुए बर राम मिले माँ। मेरी भी कामना पूर्ण करो मातू, बगला हमारा भी कष्ट।